श्रीलक्ष्मीसहस्रनामस्तोत्रम्। हरिः ओम्। नाम्नां साष्टसहस्रं च ब्रूहि गार्ग्यमहामते महालक्ष्म्या महादेव्या भुक्तिमुक्त्यर्थसिद्धये। गार्ग्युवाच सनत्कुमारमासीनं द्वादशादित्यसन्निभम् अप्रशुन्योगिनो भक्त्या योगिनामर्थसिद्धये। सर्वलौकिककर्मभ्यो विमुक्तानां हिताय वै भुक्तिमुक्तिप्रदं जप्यम् अनुब्रूहि दयानिते। सनत्कुमार भगवन् सर्वज्ञोऽसि विशेषतः आसिक्यसिद्धये नृणां क्षिप्रधर्मार्थसाधनं। कित्यन्ति मानवाः सर्वे धनाभावेन केवलं सिद्ध्यन्ति तनिनोऽन्यस्य नैव धर्मार्थकामनाः। दारिद्र्यध्वंसिनी नाम केन विद्या प्रकीर्तिता केन वा ब्रह्मविद्याभिः केन मृत्युविनाशिनी। सर्वा संसारभूतैका विद्यानां केन कीर्तिता प्रत्यक्षसिद्धिदा ब्रह्मन् दामा सक्षवतयानिते। सनत्कुमारुवाच साधुपृष्टं महाभागैः सर्वलोकहितैषिभिः महदामेष धर्मश्च नान्येषामिति मे मतिः। ब्रह्मविष्णुमहादेव महेन्द्रादिमहात्मभिः सम्प्रोक्तं कथयां यत्य लक्ष्मीनामसहस्रकं यस्योच्चारणमात्रेण दारिद्र्यान्मुच्यते नरः। किं पुनस्तच्च वाचाभिः सर्वेष्टार्थानवाप्नुयात्। अस्य श्रीलक्ष्मीदिव्यसहस्रनामस्तोत्रमहामन्त्रस्य आनन्दकर्तमशिक्लीतेन्द्रसुधादयो महात्मानो महर्षयः अनुष्टुप्छन्दः विष्णुमायाशक्तिः महालक्ष्मी परा देवता। श्रीमहालक्ष्मीप्रसादद्वारा सर्वेष्टार्थसिद्ध्यर्थे जपे विनियोगः। श्रीमिथ्यादिषडन्यासः ध्यानम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशं। पूर्णेन्दुबिम्बवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्याये चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीम्। नित्यागतानन्दनित्या नन्दिनी जनरञ्जनी नित्यप्रकाशिनी शैव स्वप्रकाशस्वरूपिणी महालक्ष्मीर्महाकाली महाकन्या सरस्वती भोगवैभवसन्धात्री भक्तानुग्रहकारिणी ईशावास्या महामाया महादेवी महेश्वरी हृल्लेखा परमाशक्तिः मातृका बीजरूपिणी नित्यानन्दा नित्यबोधा नादिनी जनमोदिनी सत्यप्रत्ययनी शैव स्वप्रकाशात्मरूपिणी त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा वाग्देवीश महारात्रिः कालरात्रिस्त्रिलोचना भद्रकाली करालीश महाकाली तिलोत्तमा काली कराळवक्त्रान्ता कामाक्षी कामदा शुभा षण्डिका षण्डरूपेशा चामुण्डा चक्रधारिणी त्रैलोक्यजननी देवी त्रैलोक्यविजयोत्तमा सिद्धलक्ष्मी क्रियालक्ष्मी मोक्षलक्ष्मी प्रसादिनी उमा भगवती दुर्गा शान्त्री दाक्षायणी शिवा प्रत्यङ्गिराधरा वेळा लोकमादा हरिप्रिया पार्वती परमादेवी ब्रह्मविद्याप्रदायिनी अरूपा बहुरूपा च विरूपा विश्वरूपिणी पञ्चभूतात्मिका वाणी पञ्चभूतात्मिका परा काली महापञ्जिका वाग्मी हविप्रत्यधिदेवता देवमाता सुरेशाना वेदगर्भाम्बिका धृतिः सङ्ख्याजादिक्रियाशक्तिः प्रकृतिर्मोहिनी मही यज्ञविद्या महाविद्या गुह्यविद्या विभावरी ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा दारिद्र्यध्वंसिनी देवी हृदयक्रन्दिवेदिनी सहस्रादित्यसङ्काशा चन्द्रिका चन्द्ररूपिणी गायत्री सोमसम्भूतिः सावित्री प्रणवात्मिका शाङ्करी वैष्णवी ब्राह्मी सर्वदेव नमस्कृता सेव्य दुर्गा कुबेराक्षी करवीरनिवासिनी जया स विजया सैव जयन्ती सा पराजिता। गुप्चिका कालिका शास्त्री वीणापुस्तकधारिणी सर्वज्ञशक्तिश्रीशक्तिः ब्रह्मविष्णुशिवात्मिका इडापिङ्गिलिका मध्या मृणाली धन्दुरूपिणी यज्ञेशानि प्रदा दीक्षा दक्षिणा सर्वमोहिनी अष्टाङ्गयोगिनी देवी निर्बीजध्यानकोशरा सर्वतीर्थिता सिद्धा सर्वपर्वतवासिनी वेदशास्त्रप्रमादेवी षडङ्कादिपदक्रमा शिवाधात्री शुभानन्दा यज्ञकर्मा स्वरूपिणी व्रतिनी मेनका देवी ब्रह्माणि ब्रह्मचारिणी एकाक्षरपराधारा भवबन्धविनाशिनी विश्वम्भरा धराधारा निराधाराधिकेश्वरा रागागुहुरमावस्या पूर्णिमानुमतिर्द्युतिः सिनीवाली शिवावश्या वैश्वदेवी पिशिङ्कला पिप्पलाशवसालाक्षी रक्षोऽग्निवृष्टिकारिणी दुष्टविद्राविनी देवी सर्वोपद्रवनाशिनी शारदा सरसन्धाना सर्वशस्त्रस्वरूपिणी युद्धमध्या स्थिता देवी सर्वभूतप्रभञ्जनी अयुद्धायुद्धरूपा च शान्ता शान्तिस्वरूपिणी गङ्गा सरस्वती वेणी यमुना नर्मदा भगा समुद्रवसनावासा ब्रह्माण्डश्रोणिमेखला पञ्चवक्त्रा दशभुजा शुद्धस्फटिकसन्निभा रक्ता कृष्णा सिदा पीता सर्ववर्णानिरीश्वरी कालिका शक्रिका देवी सत्या तु वडुगस्थिता धरुणी वारुणी नारी ज्येष्ठा देवी सुरेश्वरी विश्वम्भरा धरा कर्त्री कलार्कळविभञ्जनी सन्ध्या रात्रिर्दिवा ज्योत्स्ना कलाकाष्ठानिमेषिका ऊर्वी कात्यायनी शुभ्रा संसारार्णवधारिणी कपिला कीलिका शोका मल्लिका नवमालिका देविका नन्दिका शान्ता भञ्जिका भयभञ्जिका कौशिकी वेदिकी देवी सौरी रूपादिगाधिपा दिक्वस्त्रा च विवस्त्रा च कन्यका कमलोद्भवा श्रीसौम्या लक्षणादीता दुर्गा शूद्रप्रपोदिका श्रद्धा मेधा कृतिप्रज्ञा धारणा कान्तिरेव च श्रुतिस्मृतिधृतिधन्या बोधिरिष्टिर्मनीषिणी विरक्तिर्व्यापिनी माया सर्वमाया प्रभञ्जनी माहेन्द्री मन्त्रिणी सिंही चेन्द्रजालस्वरूपिणी अवस्थात्रयनिर्मुक्ता गुणत्रयविवर्जिता ईक्षणात्रयनिर्मुक्ता सर्वरोगविवर्जिता योगिध्यानान्दकम्या च योगध्यानपरायणा त्रिशिका विशेषज्ञा वेदान्तज्ञानरूपिणी भारती कमला भाषा पद्मा पद्मवती कृतिः गौतमी गोमती गौरी ईशाना हंसवाहिनी नारायणी प्रभाधारा जाह्नवी शङ्करात्मजा चित्रकण्ठा सुनन्दा श्री मानवी मनुसम्भवा स्तम्भिनी शोभिनी मारी ब्राह्मिणी शत्रुमारिणी मोहिनी द्वेषिणी वीरा अकोरा रुद्ररूपिणी रुद्रैकादशनी पुण्या कल्याणी लाभकारिणी देवदुर्गा महादुर्गा स्वप्नदुर्गाष्टभैरवी सूर्यचन्द्राग्निरूपा च ग्रहनक्षत्ररूपिणी बिन्दुनादकलाधीता बिन्दुनादकलात्मिका दशवायुजयाकारा कलाषोडशसंयुता काश्यपी कमला देवी नादशक्रनिवासिनी मृडाधारा स्थिरा गुह्या देविका शक्ररूपिणी अविद्या शर्वरी पुण्या जम्बासुरनिबर्हिणी श्रीकाया श्रीकलाशुभ्रा कर्मनिर्मूलकारिणी आदिलक्ष्मीर्गुणाधारा पञ्चब्रह्मात्मिका परा श्रुतिर्ब्रह्ममुखावासा सर्वसम्पत्तिरूपिणी मृतसञ्जीविनी मैत्री कामिनी कामवर्जिता निर्वाणमार्गधा देवी हंसिनी काशिका क्षमा सपर्या गुणिनी पिन्ना निर्गुणा खण्डिता शुभा स्वामिनी वेदिनी शक्या शम्भरी शक्रधारिणी दण्डिनी मुण्डिनी व्याक्री शिखिनी सोमसंहतिः चिन्तामणि शिधानन्दा पञ्चबाणप्रबोधिनी बाणश्रेणी सहस्राक्षी सहस्रभुजपादुका सन्ध्यापविस्त्रसन्ध्याख्या ब्रह्माण्डमणिभूषणा वासवी वारुणी सेना कुलिका मन्द्ररञ्जिनी जितप्राणस्वरूपा च कान्ता काम्यवरप्रदा मन्द्रब्राह्मणविद्यार्था नादरूपा हविष्मती आदर्वणी श्रुतिः शून्या कल्पनावर्जिता सती सद्दाजादिप्रमामेया प्रमिधि प्राणदा गतिः अवर्णा पञ्चवर्णा च सर्वदा भुवनेश्वरी त्रैलोक्यमोहिनी विद्या सर्वपर्त्रिक्षराक्षरा हिरण्यवर्णा हरिणी सर्वोपद्रवनाशिनी। कैवल्यपदवीरेका सूर्यमण्डलसंस्थिता सोममण्डलमध्यस्था वह्निमण्डलसंस्थिता वायुमण्डलमध्यस्था व्योममण्डलसंस्थिता शक्रिका शक्रमध्यस्था शक्रमार्गप्रवर्तिनी कोकिलाकुलसक्राशा पक्षति पङ्क्तिभावना सर्वसिद्धान्तमार्गस्था षट्वर्णा वर्णवर्जिता सदरुद्रहराधन्द्री सर्वसंहारकारिणी पुरुषा पौरुषी दुष्टि सर्वतन्त्रप्रसूदिका अर्धनारीश्वरी देवी सर्वविद्याप्रदायिनी भार्गवी भूजुषी विद्या सर्वोपनिषदास्थिता व्योमकेशाखिल प्राणा पञ्चघोषविलक्षणा पञ्चकोशात्मिका प्रत्यक् पञ्चब्रह्मात्मिका शिवा जगज्जरजनिद्रीश पञ्चघर्मप्रसूदिका वाग्देव्या परणाकारा सर्वकाम्यस्थिता स्तुतिः अष्टादशचतुष्षष्टि पीडिका विद्ययायुधा कालिका कर्षणी श्यामा यक्षिणी किन्नरेश्वरी केतकी मल्लिकाशोका वाराही धरणी ध्रुवा नारसिंही महोक्राश्या भक्तानामार्तिनाशिनी अन्तर्बला स्थिरा लक्ष्मी जरामरणनाशिनी श्रीरञ्जिता महामाया सोमसूर्याग्निलोचना अदितिर्देवमाताश अष्टपुत्राष्टयोगिनी अष्टप्रकृतिरष्टाष्ट विभ्राजद्विक्रुधाकृतिः दुर्भिक्षध्वंसिनी देवी सीता सत्या च रुक्मिणी यादिजा भार्गवी देवी देवयोनिस्तपस्विनी शाकम्भरी महाशोना गरुडोभरि संस्थिता सिंहा व्यक्रघा देवी वायुगा समहात्रिका अकारादीक्षकारान्ता सर्वविद्यादिदेवता मन्त्रव्याख्याननिपुणा ज्योतिःशास्त्रैकलोचना इडापिङ्गिलिघामध्या सुषुम्ना क्रन्दिभेदिनी कालचक्राश्रयोपेदा कालचक्रस्वरूपिणी वैशारादिमतिश्रेष्ठा वरिष्ठा सर्वदीपिका वैनायकी वरारोहा श्रोणिवेला बहिर्बलिः जम्बिनी जृम्भिणी जृम्भ कारिणी गणकारिका शारणी चक्रिकानन्दा सर्वव्याधिचिकित्सकी देवकी देवसङ्काशा वारिधि करुणाकरा सर्वरी सर्वसम्पन्ना सर्वपापप्रभञ्जनी एकमात्रा द्विमात्रा च त्रिमात्रा च तथा परा अर्थमात्रा परा सूक्ष्मा सूक्ष्मार्थार्थपरापरा एकवीर्या विशेषाख्या षष्ठी देवी मनस्विनी नैष्कर्म्या निष्कला लोका ज्ञानकर्मादिका गुणा सपन्त्वानन्दसन्दोहा व्योमाकारा निरूपिता गत्यपत्यात्मिका वाणी सर्वालङ्कारसंयुधा साधुबन्धपदन्यासा सर्वौकोकडिकावलिः षट्कर्मा कर्कशाकारा सर्वकर्मविवर्जिता आदित्यवर्णा कामिनी वररूपिणी ब्रह्माणि ब्रह्मसन्धाना वेदवागीश्वरी शिवा पुराणज्ञानमीमांसा धर्मशास्त्रागमाश्रिता सत्यो वेदवती सर्वा हंसी विद्यादिदेवता विश्वेश्वरी जगत्तात्री विश्वनिर्माणकारिणी वैदिकी वेदरूपा च कालिका कालरूपिणी नारायणी महादेवी सर्वतत्त्वप्रवर्तिनी हिरण्यवर्णरूपा च हिरण्यपदसम्भवा कैवल्यपदवी पुण्या कैवल्यज्ञानलक्षिता ब्रह्मसम्पत्तिरूपा च ब्रह्मसम्पत्तिकारिणी वारुणी वरुणाराध्या सर्वकर्मप्रवर्तिनी एकाक्षरपरायुक्ता सर्वदारिद्र्यभञ्जिनी पाशाङ्कुशान्विधा दिव्या वीणा वाक्याक्षसूत्रपृत् एकमूर्ति स्त्रीमूर्ति मधुकैडभञ्जनी साङ्ख्या साङ्ख्यवती ज्वाला ज्वलन्ती कामरूपिणी जागृति सर्वसम्पत्ति सुषुप्ता स्वेष्टदायिनी कपालिनी महादंष्ट्रा प्रकुडी कुडिलानना सर्वावासा सुवासा च प्रत्यष्टिच्च शिक्वरी छन्दोघनप्रतीकाशा कल्माक्षी करुणात्मिका सुसूक्ष्मती महाकोशा कटकसर्मतराशनिः शिल्पवैचित्र्यविद्योदा सर्वधोभद्रवासिनी अचिन्त्यलक्षणाकारा सूत्रपाश्यनिबन्धना सर्ववेदान्तसम्पत्तिः सर्वशास्त्रार्थमातृका अकारादिशकारान्ता मात्रावर्णकृतस्थला सर्वलक्ष्मी सदानन्दा सारविद्या सदाशिवा सर्वज्ञा सर्वशक्तिश्च केशरीरूपकोशिता अनिमादिगुणो भेदा पराकाष्ठा परागतिः हंसयुक्तविमानस्था हंसारूढा शशिप्रभा भवानी वासनाशक्तिः आकृतिस्था किलाकिला तन्द्रहेतुर्विचिन्द्राङ्गी व्योमगङ्गा विनोदिनी वर्षाश वार्षिका सैव ऋग्यजुःशामरूपिणी महानदी नदी पुण्या। कन्यपुण्यगुणक्रिया समाधिकदलप्यार्था श्रोतव्या स्वप्रिया कृणा नामाक्षरपरा देवी उपसर्गनगाञ्जिता निपादोरुद्वयी जङ्का मातृघा मन्त्ररूपिणी आसिना सयाना च तिष्ठन्ती धावनादिका लक्ष्यलक्षणयोघाट्या तद्रूपगणनाकृतिः सैकरूपा नैकरूपा सेन्दुरूपा तथाकृतिः समासतत्तिधाकारा विभक्तिवशनात्मिका स्वाहाकारा स्वधाकारा श्रीभत्यर्थाङ्गनन्दिनी गम्भीरा गहना गुह्या योनिलिङ्गार्थधारिणी शेषवासुकी संसेव्या शबलावरवर्णिनी कारुण्याकार सम्पत्तिः कीलकृन्मन्द्रकीलिका शक्तिबीजात्मिका सर्व मन्त्रेष्टाक्षयकामना आग्नेयी पार्थिवा आभ्या वायव्या व्योमकेतना सत्यज्ञानात्मिकानन्दा ब्राह्मी ब्रह्मसनातनी अविद्यावासना माया प्रकृति सर्वमोहिनी शक्तिर्धारण शक्तिश्च सितशिशक्तियोगिनी वक्त्रारुणा महामाया मरीषिर्मदमर्दिनी विराट् स्वाहा स्वधा शुद्धा निरूपास्ति सुपक्तिका निरूपिता त्वयि विद्या नित्या नित्या स्वरूपिणी वैराजमार्गसञ्चारा सर्वसत्पददर्शिनी जालन्धरी मृढानीश भवानी भवपञ्जनी त्रैकालिका ज्ञानधन्धुः त्रिकालज्ञानधायिनी नादातीता समृद्धिः प्रज्ञा दात्री रूपा त्रिपुष्करा पराजिता विधानज्ञा विशेषितगुणात्मिका हिरण्यकेशिनी हेम ब्रह्मसूत्रविसक्षणा असङ्ख्येयपरार्तान्त स्वयव्यज्जनवैखरी मधुजिह्वा मधुमदी मधुमासोदया मधुः माधवी स महाभागा मेघगम्भीरविनिष्मना ब्रह्मविष्णु महेशादि ज्ञानदव्यार्थविशेषका दर्भौ वह्निशिखाकारा ललाटे सन्दसन्निभां भ्रूमध्ये भास्कराकारा सर्वधाराकृतिर्हृदि कृतिकादिपरण्यन्त नक्षत्रेष्टर्चितोदया गृहविद्यात्मिका ज्योति ज्योतिर्विन्मदिजीविका ब्रह्माण्डगर्भिणी बाला सप्तावरणदेवता वैराजोत्तमसाम्राज्या कुमारकुशलोतया पगला भ्रमराम्बा च शिवधूति शिवात्मिका मेरुविद्यान्तसंस्थाना काश्मीरपुरवासिनी योगिनिद्रा महानिद्रा विनिद्रा राक्षसाश्रिता सुवर्णदा महागङ्गा पञ्जाख्या पञ्चसंहतिः सुप्रजाता सुवीरा च सुपोषा सुबधिः शिवा सुग्रहा रक्तबीजान्ता हतगन्धर्वजीविता समुद्रव्योममध्यस्था समबिन्दुसमाश्रया सौभाग्यरसजीवादुः सारासारविवेककृतक् त्रिवल्यादिसुपुष्टाङ्गा भारती परदाश्रिता नादब्रह्ममयी विद्या ज्ञानब्रह्ममयी परा ब्रह्मनाडी निरिक्तिश्च ब्रह्मकैवल्यसाधनं कालिकेयमहोधार वीरविक्रमरूपिणी पडभाग्निशिखावक्त्रा महाकपलतर्पणा महाभूता महादर्भा महाशारा महाक्रतुः पञ्चभूता महाक्राशा पञ्चभूतादिदेवता सर्वब्राह्मणा सम्पत्तिः सर्वरोगप्रतिक्रिया ब्रह्माण्डान्तर्बहिर्व्याप्ता विष्णुवक्षो विभूषिणी शाङ्करी विधिवक्त्रस्था प्रवरावरहेतुकी हेममाला शिखामाला त्रिशिखा पञ्चमोशना सर्वागम सदासारा मर्यादा यादुभञ्जनी पुण्यश्लोकप्रबन्धाढ्या सर्वान्तर्यामिरूपिणी सामगानसमाराध्या श्रोतृकर्णरसायणं जीवलोकैकजीवादुः पत्रोधारविलोकना तडित्कोडिलसत्कान्तिः धरुणी हरिसुन्दरी मीननेत्रा सेन्द्राक्षी विशालाक्षी सुमङ्गला सर्वमङ्गलसम्पन्ना साक्षान्मङ्गलदेवता देहि हृत् दीपिका दीप्तिः जिह्मपापप्रणाशिनी अर्धचन्द्रोलसद्दंष्ट्रा यज्ञवाडी विलासिनी महादुर्गा महोत्साह महादेवफलोदया डागिनीट्या सागिनीट्या शागिनीट्या समत्सजूट निरङ्कुशा नागिवन्द्या षडाधारादिदेवता भुवनज्ञाननिःश्रेणी भुवनाकारवल्लरी शाश्वती शाश्वताकारा लोकानुग्रहकारिणी सारसी मानसी हंसी हंसलोकप्रदायिनी चिन्मुद्रालङ्कृतकरा कोटिसूर्यसमप्रभा सुखप्राणिशिरोरेखा सददृष्टप्रदायिनी सर्वसाङ्कर्यदोषज्ञी गृहोपद्रवनाशिनी शूद्रजन्तुभयग्नी च। विषरोगादिभञ्जनी सदा शान्ता सदा शुद्धा गृहछिद्रनिवारिणी कलिदोषप्रशमनी कोलाहलपुरस्थिता गौरीलाक्षणिकी मुख्या जगन्याकृतिविर्जिता मायाविद्यामूलभूता वासवी विष्णुसेदना वादिनी वशुरूपा च वशुरत्नपरिषदा छान्दसी चन्द्रहृदया मन्द्रस्वच्छन्दभैरवी वनमाला वैजयन्ती पञ्चदिव्यायुधात्मिका पीताम्बरमयी सञ्जत् कौस्तुभा हरिकामिनी नित्यादत्या रमा रामा रमणी मृत्युभञ्जनी ज्येष्ठाकाशादनिष्टान्ता शराङ्गी निर्गुणप्रिया मैत्रेया मित्रविन्दाश शेष्यशेषकलाशयां वारणासी वासलभ्या आर्यावर्तजनस्तुधा जगदुत्पत्ति संस्थाना संहारत्रयकारणं त्वमम्बा विष्णुसर्वस्वं नमस्तेऽस्तु महेश्वरि नमस्ते सर्वलोकानां जनन्यै पुण्यमूर्तये सिद्धलक्ष्मी महालक्ष्मी महालक्ष्मी नमोऽस्तु ते। सत्योजादादिपञ्चाग्नि रूपा पञ्चकपञ्चका यन्त्रलक्ष्मीर्भवत्याधीरात्यात्ये ते नमो नमः। सृष्ट्यादिकारणाकारा विदते दोषवर्जिते जगल्लक्ष्मी जगन्मात विष्णुपन्थी नमोऽस्तु ते। नवकोटिमहाशक्ति समुभास्य पदाम्बुजे क्वनत्सौवर्णरत्नाट्या स्वर्वाभरणभूषिता अनन्तनित्यमहिषी प्रपञ्चेश्वरनायकी अत्युश्रितपदान्तस्ते परमव्योमनायिके नागपृष्ठकदारात्ये विष्णुलोकविलासिनी वैकुण्ठराजमहिषी श्रीरङ्गनगराश्रिते रङ्गनायकी भूपुत्री कृष्णे वरदवल्लभे कोटिब्रह्मादिसंसेव्ये कोटिरुद्रादिसेविते मादुलुङ्गमयं खेटं सौवर्णशशकं तथा पद्मद्वयं पूर्णकुम्भं कीरं सवरधापये पाशमङ्कुशकं चङ्कं शक्रं शूलं कृपानिकां धनुर्भानौ साक्षामालां चिन्मुद्रामभिबिभ्रति अष्टादशभुजे लक्ष्मी महाष्टादशपीठके भूमिनीलादिसंसेव्ये स्वामी सिद्धानुवर्धिनी पद्मे पद्मालये पद्मे पूर्णकुम्भाभिशेषिते इन्दिरेन्दिराभाक्षी क्षीरसागरकन्यके भार्गवी ध्वं स्वतन्त्रे च वशीकृतजगत्पतिः मङ्गलं मङ्गलानां त्वं देवतानां च देवतां त्वमुत्तमोदमानां च त्वं श्रेयः परमामृतं धनधान्यभिवृद्धिश्च सार्वभौमसुकोश्रयाः आन्दोलिकादिसौभाग्यं मद्देवादिमहोदयः पुत्रपौत्राभिवृद्धिश्च विद्याभोगबलादिकम् आयुरारोग्यसम्पत्तिः अष्टैश्वर्यं त्वमेव हि परमेशविपुत्तिश्च सूक्ष्मात् सूक्ष्मतरा गतिः सदा या भाङ्गसन्दत्त ब्रह्मेन्द्रादिपदस्थितिः अव्याहतमहाभाग्यं त्वमेव शोभ्यविक्रमः समन्वयच्च वेदानाम् अविरोधस्त्वमेव हि निःश्रेयसपदप्राप्ति साधनं फलमेव च श्रीमन्त्रराजराज्ञी च श्रीविद्याक्षेमकारिणी श्रीं बीजजपसन्तुष्टा ऐं ह्रीं श्रीं बीजपालिका प्रपत्तिमार्गसुलभा विष्णुप्रथमकिङ्करी क्लीङ्गारार्थसवित्रीश सौमकल्यादिदेवता श्रीषोडशाक्षरी विद्या श्रीयन्त्रपुरवासिनी सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। सनत्कुमार उवाच एवं स्तुता महालक्ष्मीर्ब्रह्मरुद्रादिभिः सुरैः नमद्भिरार्थैर्दीनैः च निःस्वत्वैर्भोगवर्जितैः ज्येष्ठाजूष्टैः च निःश्रिकैः संसारात् स्वपरायणैः विष्णुपत्नी ददौ तेषां दर्शनं दृष्टिदर्पणं शरद्भूर्णेन्दुकोट्याप धवलापाङ्गवीक्षणैः सर्वा सत्त्वसमाविष्टा शान्ते हृष्टा वरं ततौ। महालक्ष्मीरुवाच नाम्नां साष्टसहस्रं मे प्रमादात्वापि यः सकृत् कीर्तयेत्तत्कुले सत्यं वसाम्या चन्द्रतारकं किं पुनर्नियमा जप्तुः मतैकशरणस्य च मातृवत्सानुकम्पाहं पोषकीस्यामहर्निशं मन्नामस्मरतां लोके दुर्लभं नास्ति चिन्तितं मत्प्रसादेन सर्वेऽपि स्वस्वेष्टार्थमवाप्स्यत लुप्तवैष्णवधर्मस्य मत्प्रदेष्ववकीर्तिनः भक्तिप्रभतिहीनस्य जप्वन्त्यो नाम्नां जपोऽपि मे। तस्मादवश्यं तैर्दोषैः विहीनः पापवर्जितः। जपेत्साष्टसहस्रं मे नाम्नां प्रत्ययमादरात्। साक्षादलक्ष्मीपुत्रोऽपि दुर्भाग्योऽप्यलसोऽपि वा अप्रयत्नोऽपि मूढोऽपि विकलफलितोऽपि वा अवसात् प्राप्नुयात् भाग्यं मत्प्रसादेन केवलं। स्पृहेयमशिराद्देवाः वरदानाय चापिनः। तथामि सर्वमिष्टार्थं लक्ष्मीति स्मृतां ध्रुवम्। सनत्कुमार उवाच। इत्युक्त्वान्तर्तदे लक्ष्मीर्वैष्णवी भगवत्कला। इष्टापूर्तं सचुकृतं भागधेयं सचिन्तितं। स्वं स्वं स्थानं स भोगं च विजयं लेपिरे सुराः। तदेतत् प्रवदाम्यत्य लक्ष्मीनामसहस्रकं। योगिनः पठतः क्षिप्रं सिद्धिदार्थानवाप्स्यत। कार्गय उवाच। शरत्कुमारयोगीन्द्र इत्युक्त्वा स दयानिधिः। अनुगृह्य ययौ शुभ्रं दांशस्त्वादशयोगिनः। तस्मादेतत् रहस्यं च गोप्यं जाप्यं प्रयत्नतः। अष्टम्यां चतुर्दश्यां नवम्यां भृगुवासरे पौर्णमास्याममायं च पर्वकाले विशेषतः। जपेत्वा नित्यकार्येषु सर्वान् कामानवाप्नुयात्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी लक्ष्मीः देवी नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि लक्ष्मीदेवी।